न केनापि प्रमाणेन निर्विशेषं वस्तु प्रतिपाद्यते इति पूर्वमेव उक्तम् इति ग्रन्थः। नेतरोनुपत्तेः इति सूत्रे निरुपाधिकविपश्चित्वं जीवेन असम्भवति इति कृत्वा मुक्तावस्थोऽपि जीवः मान्तवर्णिकः भवितुं नार्हति इत्युक्तम्। न केवलं विपश्चित् शब्दः अत्र असङ्गतः जीवे, अपितु सर्वप्रमाणविरोधः वर्तते यदि जीवः मान्तवर्णिकः भवति इति अत्र उच्यते। कथम् इति चेत् केनापि प्रमाणेन निर्विशेषं वस्तु प्रतिपाद्यते इति जिज्ञासाधिकरणसिद्धान्ते एव उक्तम्, महासिद्धान्ते उक्तम्। यतो वाचो निवर्तन्ते इति अत्र वाक्यं वर्तते अस्मिन् प्रकरणे। इदं वाक्यं ब्रह्मणः निर्विशेषत्वं प्रतिपादयति। अतः निर्विशेषं ब्रह्मैव आनन्दमयः इति शङ्का न कर्तव्या इति अत्र वदति। कथम् इति चेत् यतो वाचो निवर्तन्ते इति वाक्यं वाङ्मनस अगोचरत्वं ब्रह्मणः न वदति। कुतः? वाङ्मनस अगोचरत्वं ब्रह्मणः इति वदति तद्वाक्यं तदा निर्विशेषत्वं न प्रतिपाद्येत, तुच्छत्वमेव प्रतिपाद्येत। इदं वाक्यं वाङ्मनस अगोचरत्व प्रतिपादनकरम् इति यद्युच्येत तर्हि वाक्यपर्यालोचने निर्विशेषत्वं न लभ्येत, निष्प्रमाणकत्वं लभ्येत। निष्प्रमाणकत्वं तावत् तुच्छत्वं, ब्रह्मणः तुच्छत्वमेव लभ्येत इति वदति। तथा सति महती आपत्तिः भवति। ब्रह्मविदाप्नोति परम् इत्यारभ्य सोष्ठते सर्वान् कामान् सः ब्रह्मणा विपश्चिता इति ब्रह्मणः विपश्चित्वम् उक्तम्। तस्माद्वा एतस्मादात्मना आकाशसम्भूतः इत्यारभ्य सर्वजगत्कारणत्वम् उक्तम्। सत्यं ज्ञानवन्तं ब्रह्म इत्यादिना यदेष आकाश आनंदो न स्यात् इत्यादिना च ब्रह्मणः ज्ञानानन्दस्वरूपत्वम् उक्तम्। को ह्येवान्यात् कः प्राण्यादित्यनेन इतरान् प्रति आनन्दयितृत्वम् उक्तम्। कामादेव जगत्सृष्टृत्वम् उक्तम्। सोकामयत इत्यनेन तदुक्तम्। सृज्यवर्गानुप्रवेशकृत तदात्मकत्वम् तदनुप्रविश्य तच्च निरुक्तं च निलयनं च निलयनं च सत्यं च अनुतं च सत्यं भवति इत्यनेन अनुप्रवेशकृत तदात्मकत्वम् उक्तम्। असतो भयं गतो भवति असतस्य भयं भवति इत्यनेन भयाभयहेतुत्वम् उक्तम्। वायुवादित्यादीनां प्रशासितत्वम् उक्तम्। शतगुणित उत्तरक्रमेण निरतिशय आनन्दवत्वं च भीषास्माद् वादभवति इत्यनुवादे उक्तम्। तत्रैव स यश्चायं पुरुषे यश्चासावादित्ये इति आदित्यमण्डलान्तरवर्तित्वम् उक्तम्।
एवं सर्वं त्वा वाङ् मनस अगोचरत्वम् इति उच्यते तर्हि भ्रान्तिजल्पितं स्यात्। एतादृशः बहवः धर्माः प्रामाणिकः उक्ताः। एतत् कथनानन्तरं निष्प्रमाणकत्वम् उच्यते चेत् भ्रान्तिजल्पितं भवति। अपि च यतो वाचो निवर्तन्ते इति यद्वाक्यं वर्तते तद्वाक्यं ब्रह्म विषयकं न, ब्रह्मगत आनंद विषयकम्। षष्ठ्या ब्रह्मभेदो ज्ञायते आनंदे। ब्रह्मगते आनंदे यतो वाचो निवर्तन्ते इति वाङ्मनस अगोचरत्वम् उक्त्वा वाङ्मनस अगोचरं ब्रह्मण आनन्दं विद्वान् इति समापनं कृतम्। एवञ्च ब्रह्मणः आनन्दः वाङ्मनस अगोचरः इत्युक्त्वा आनन्दं ब्रह्मणो विद्वान् इति कथनं जरद्गवादिवाक्यवत् भविष्यति। वाचि अनन्तर्गतं भविष्यति। ब्रह्मणः आनन्दः वाङ्मनस अगोचरः। तादृश आनन्दं विद्वान् इत्युच्यते चेत् परस्पर व्याहतार्थकत्वं भवति। वाच् अनन्तर्गतत्वं नाम व्याहतार्थकत्वं। जरद्गवादिवाक्यमिति शबरस्वामिना निर्दिष्टम्। जरद्गवाः कम्बलभद्रकाणि इति एकं वाक्यम् अस्ति। परस्पर आनन्दितार्थकं वाक्यं वर्तते। तत् शास्त्रे जरद्गवादिवाक्यम् इत्युच्यते। तद्वत् वाङ्मनस अगोचरत्व कथनपूर्वकं तद्वेदनकथनं जरद्गव वाक्यतुल्यत्वम् इति उच्यते अत्र। तद्वत् पुनः वदामि, तद्वत् वाङ्मनस अगोचरत्व प्रतिपादनपूर्वकं ब्रह्मानन्दस्य वेदनप्रतिपादकत्वं यद्युच्यते तद्भविष्यति इत्यभिप्रायः। तर्हि किमुच्यते चेत् शतगणित उत्तरक्रमेण ब्रह्मानन्दः अत्यन्तम् अतिशयितः इति पूर्वम् उक्तम्। तदनन्तरं शतगुणित उत्तरक्रमेण यः ब्रह्मानन्दः उक्तः सः आनन्दः यदिति परिच्छेत्तुम् अयोग्यः इति यतो वाचो निवर्तन्ते इत्यनेन उच्यते। अतः विरोधो नास्ति। वाङ्मनस अगोचरत्वं ब्रह्मानन्दस्य नोच्यते, वाङ्मनस अपरिच्छिन्नत्वं ब्रह्मानन्दस्य उच्यते इत्यभिप्रायः। एवं यत्तारयितुं ब्रह्मण आनन्दं यः जानाति सः कुतश्चन न बिभेति। कुतश्चन इत्यस्य संसारादित्यर्थः। किञ्च अस्य मान्त्रवर्णिकस्य विपश्चितः सोगावयति इति वक्ष्यमाण स्वसङ्कल्प अवकल्प्त जगज्जन्मस्थिति जगदान्तरात्मत्वादेः मुक्तात्मस्वरूपादन्यत्वं सुस्पष्टमेव। अयं मान्त्रवर्णिकः विपश्चित् सोगावयत बहुस्यां प्रजायेय इत्यारभ्य स्वसङ्कल्पादेव सर्वसृष्टत्वेन उक्तः। अनन्तरं जगद अन्तरात्मत्वेन उक्तः। तदनुप्रविश्य सत्यत्यच्चा भवति इत्यनेन एतत् सर्वं मुक्तात्मनः न भवति। मुक्तात्मा न जगत्कारणं, मुक्तात्मा न जगदन्तर्यामी। एतस्य आत्मनः मान्त्रवर्णिकस्य विपश्चितः उक्ताः धर्माः
मुक्ते असंभाविताः। इतश्च उभयावस्थात् पुस्तकात्मनः अन्यः आनन्दमयः तस्माद्वा यदस्मादात्मनाकाशसम्भूतः इति मान्त्रवर्णिकं ब्रह्म व्यञ्जयत् वाक्यम् अन्नमय प्राणमय मनोभ्यः जीवादपि मनोभ्य इव जीवादपि तस्य भेदं व्यपदिशति। अयमाशयः भेदव्यपदेशः वर्तते। मान्त्रवर्तिकम् इदं ब्रह्म आत्मशब्देन उक्तम्। अयम् आत्मा अन्नमयात् भिन्नः इति तस्माद्वा यदस्मात् अन्नमयात् अन्योन्तर आत्मा इति अन्नमयात् अयम् आत्मा भिन्नः। अयमात्मा नाम मान्त्रवर्णिकः आत्मा भिन्नः। प्राणमयात् अयम् आत्मा भिन्नः इति उत्तरत्र अनुवाके उच्यते। मनोमयात् अयम् आत्मा भिन्नः इति उत्तरत्र अनुवाके उच्यते। यथा अचेतनेभ्यः तेभ्यः भिन्नः इति स्पष्टम् अभिहितं तथा चेतनात् जीवादपि भिन्नः इति तस्माद्वा इतस्मात् विज्ञानमयात् अन्योन्तर आत्मा आनन्दमयः इति स्पष्टमेव ज्ञायते इति अस्य सूत्रस्य अर्थः। उभयावस्थादित्युक्तमस्ति अवतरणिकायाम्। विज्ञानमय शब्देन संसारी मात्रं नोक्तम्। यतः विज्ञानमयः तावत् आत्मस्वरूपः, सः शुद्धावस्था अशुद्धावस्थश्च। एवञ्च उभयावस्थात् जीवात् आनन्दमयः भिन्नः इति लभ्यते। इतश्च जीवादन्यः कामाच्च नानुमानापेक्षा इति। विज्ञानं तादृश कारणं यज्ञकारणं तत् संसारजीवानामेव कृत्वा तत्र विवक्षा संसारजीवास्ति। सत्यं विज्ञानयज्ञं तनुते कर्माणि तनुते च इत्यत्र संसारी उक्तः। अनन्तरं विज्ञानमयादित्यं किल, तत्र विज्ञानमय शब्दः स्वरूपपरः इत्युक्तमस्ति। विज्ञानमय शब्दस्य तावत् शुद्धजीवः एव अर्थः इति पूर्वमेव तत्र त्रिभिः प्रकारैः अर्थवर्णनकाले उक्तमस्ति। विज्ञानयज्ञं तनुते इत्यत्रापि विज्ञानशब्दः शुद्धजीवपरः एव। यज्ञकर्तृत्वं तावत् शरीरवेषेण भवति। यतः सशरीरस्य विज्ञानत्वं तु नास्ति किल। यतः सशरीरस्य विज्ञानत्वं नास्ति। देवदत्तः यज्ञं तनुते, देवदत्तः कर्माणि तनुते इत्येव लोके प्रयोगः वर्तते। चित्स्वरूपः गच्छति इति लोके प्रयोगः अस्ति वा? परन्तु विज्ञानशब्दस्य सशरीरः इत्यर्थः नास्ति। विज्ञानयज्ञं तनुते इत्यत्र शरीरवेषेण तस्य यत् यज्ञादिकर्तृत्वं तदेव उच्यते। परन्तु विज्ञानशब्दस्तु शुद्धजीवपरः एव। प्रश्नः समीचीनः एव। कामाच्च अनुमानापेक्षा इत्यस्ति। तत्र न अनुमानं नानुमानं, नानुमानं न सन्धिः मया एवं प्रदर्श्यते। न अनुमान इति अथवा अनुमान इति वा भवतु। अनुमानशब्दस्य प्रधानमित्यर्थः। जीवः अविद्यापरवशः। अविद्याशब्दस्य प्रकृतिः अर्थः, कर्म वा अर्थः। जीवः अविद्यापरवशः। तस्य जगत्कारणत्वं यदि उच्यते तर्हि अचिद्वस्तु संसर्गापेक्षा भवति। अचिद्वस्तु संसर्गापेक्षा भवति। पश्यतु, इदानीं देवदत्तः
पुत्रं सृजति, शरीरेण सह न सृजति। शुद्धः जीवः पुत्रादिकं न सृजति, घटादिकं न करोति। अचिद्वस्तु संसर्गापेक्षा आनुमानिक प्रधानादिशब्दवाच्य अचिद्वस्तु संसर्गम् अपेक्षते। अचिद्वस्तु शब्देन शरीरं विवक्षितम्। तथैव हि चतुर्मुखादीनां कारणत्वं दृष्टम्। तस्मिन् अण्डे भवद्ब्रह्मा सर्वलोकपितामहः इत्युक्तौ तत्र किं भवति? सर्वलोकपितामहः सः शरीरविशिष्टः सन् अण्डान्तर्वर्ति पदार्थ जातुं सृजति। इह च सो कामयेत बहुस्यां प्रजायेय इति अचित् संसर्गरहितस्य स्वकामादेव विचित्र जगत् विचित्र चेचित् वस्तुनः सृष्टिः इदं सर्वमसृजेत इदं किञ्च इति आम्नायते। तत्र कुत्रापि अचिद्वस्तु संसर्गः उक्तो वा? सो कामयेत बहुस्यां प्रजायेयेति, सः अकामयेत बहुस्यां प्रजायेयेति शरीरसम्बन्धस्तु नोक्तः। कामाच्च सः सृजति। तत्र सूत्रार्थः एवं वक्तव्यः। जीवस्य जगत्कारणत्वे अनुमानापेक्षा स्यात्। अनुमानापेक्षा स्यात्। अत्र तु अनुमानापेक्षा नास्ति, कामादेव सृजति इति सूत्रार्थः। जीवस्य जगत्सृष्टुत्वे अनुमानापेक्षा भवेत्। अत्र तु अनुमानापेक्षा न श्रूयते, कामादेव सृष्टिः श्रूयते इति सूत्रार्थः। सर्वमपि सूत्रम् अनुमानपरतया निर्वाह्यम् इति निर्बन्धः नास्ति। इतश्च जीवादन्यः आनन्दमयः अस्मिन्नस्य च तद्योगं शास्ति। अस्मिन् आनन्दमये अस्य जीवस्य तद्योगम् आनन्दयोगं शास्ति शास्त्रम्। अस्मिन् आनन्दमये जीवस्य तद्योगम् आनन्दयोगं शास्ति शास्त्रम् इति। अर्थः इति चेत् आनन्दमयस्य सम्बन्धेन अयम् आनन्दी भवति इत्युक्तम्। अस्मिन् आनन्दमये अस्य जीवस्य आनन्दयोगं शास्ति इत्यस्ति अर्थः। अर्थः इति चेत् रसो वै सः रसगृह्येवायं लब्ध्वा आनन्दी भवति इति। अस्मिन् प्राप्ते अस्य जीवस्य आनन्दयोगो भवति इति कथनेन जीवात् भिन्नः इति लभ्यते। रसशब्दाभिधेय आनन्दमयलाभात् अयं जीवशब्दाभिलपनीयः आनन्दी भवति इत्युच्यमाने यल्लाभात् यः आनन्दी भवति सः स एवेति अनुन्मत्तः को ब्रवीति इत्यर्थः। अत्र अर्थः स्पष्टः ज्ञातो वा? तत्र यल्लाभात् यः आनन्दी भवति सः स एव इति। आनन्दमयः जीवभिन्नः, आनन्दमयः जीवभिन्नः, जीवभिन्नः जीवानन्द हेतुत्वात् इत्युक्तौ पूर्वसूत्रेण बहुवृत्यं भवति। आनन्दमयः जीवभिन्नः जीवानन्द हेतुत्वात् इत्युक्तौ पूर्वं तद्धेतुव्यपदेशाच्च इति सूत्रेण बहुवृत्यं भवति। तर्हि इदं सूत्रं पौनरुक्त्यावहं भवति इति प्रश्नः।
अत्र अयं प्रश्नः भवति पूर्वसूत्रेण अनुवृत्त्यं भवति इति। तत्र श्रुतप्रकाशिकायां समाधानम् उक्तं तद्धेतु व्यपदेशाच्च अस्मिन्नस्य च तद्योगं शास्त्री इति सूत्रयोः इयं भिदा नाम भेदः। पूर्वत्र सामान्येन समस्तसुखहेतुत्वम् उक्तम्, अत्र मोक्षहेतुत्वं च उक्तम् इति। अस्मिन्नस्य च तद्योगं शास्त्री इत्यनेन मोक्षहेतुत्वम् उच्यते, तद्धेतु व्यपदेशाच्च इत्यनेन सामान्यतः आनन्दहेतुत्वम् उच्यते, अतः भेदः इति। भवता एवं वक्तुं शक्यते तत्र श्रुतौ प्राण्यादित्यनेन मोक्षहेतुत्वम् उक्तं किल इति चेत्, तथा उक्तं चेदपि मोक्ष अमोक्ष साधारण्येन आनन्दहेतुत्वं श्रुत्यर्थः किल, अतः भेदः लब्धः इति। यद्वा पूर्वसूत्रम् उपायपरम् एतत्तु उपेयपरम् इति भिदा इति। पूर्वसूत्रं तावत् उपायपरम्, अत्र तु उपेयपरम्। अयम् आशयः। पूर्वसूत्रे भगवतः आनन्दहेतुत्वम् उक्तम्, अत्र तावत् भगवतः प्राप्यत्वम् उच्यते। मुक्तप्राप्यत्वम् अत्र हेतुः, तत्र मुक्तिहेतुत्वं हेतुः इति भेदः। तद् अवश्यं ज्ञातव्यमतः पूर्वसूत्रेण पौनरुक्त्यं भवति इति कश्चित् पृच्छेत्। एवम् आनन्दमय परं ब्रह्मेति निश्चिते सति यदेष आकाश आनन्दः विज्ञानम् आनन्दं ब्रह्म इत्यादिषु आनन्दशब्देन आनन्दमयेव परामृश्यते इति ग्रन्थः। अस्मिन्नस्य च तद्योगं शास्त्री इति सूत्रे यदेष आकाश आनन्दो न स्यात् रसक्येवायं लब्ध्वानन्दो भवति, रसक्येवायं लब्ध्वानन्दी भवति इत्यत्र आनन्दः प्राप्यः इत्युक्तम्, आनन्दमयः प्राप्यः इति नोक्तम्। आनन्दः मोक्षहेतुः सुखहेतुः इत्युक्तम्, आनन्दमयः सुखहेतुः इति नोक्तम्। तर्हि अस्मिन् अधिकरणे आनन्दमयः कः इति प्रश्नः। आनन्दः मोक्षहेतुः, आनन्दः सुखसामान्यहेतुः इति कथनेन को लाभः? प्रश्नः आनन्द आनन्दमययोः भेदः इति। तत्र समाधानार्थम् इयं भाष्यपङ्क्तिः। आनन्दमयः परं ब्रह्म इति निश्चयो जातः। कथं निश्चयो जातः? अभ्यस्यमान आनन्दवत्वात्, शतगुणित उत्तरक्रमेण अभ्यस्यमान आनन्दवत्वात् आनन्दमय परमात्मा इति निश्चयः जातः। तदनन्तरं यदेष आकाश आनन्दो न स्यात् कोऽप्येवान्यात् कः प्राण्यात् इत्यत्र विज्ञानम् आनन्दं ब्रह्म इत्यादिषु यः आनन्दशब्दः वर्तते तेन शब्देन आनन्दमय एव परामृश्यते, यथा विज्ञानशब्देन विज्ञानमयः परामृश्यते इति। विज्ञानं यज्ञं तनुते इत्यत्र विज्ञानशब्दः स्वप्रकाशत्वात् आत्मनः आत्मपरः अथवा तद्गुणसारत्वात् तद्व्यपदेशप्राज्ञवत् ज्ञानमस्य सारभूतः गुणः इति कृत्वा ज्ञानाश्रयश्चेतनः ज्ञानवाचिना शब्देन व्यपदिश्यते इति प्रकारद्वयम् उक्तम्। तथापि कस्मिन् अंशे दृष्टान्तः इति चेत् विज्ञानशब्देन यथा विज्ञानमयः जीवः उच्यते इति पूर्वम् उक्तं तद्वत् आनन्दशब्देनापि आनन्दमयः एव उच्यते। अत एव आनन्दं ब्रह्मणो विद्वान् इति व्यतिरेकनिर्देशः इति। अत एव इत्यस्य व्याख्यानं
आनंद आनंदमयोः एकविषयत्वेनैव आनंदं ब्रह्मणो विद्वान् इति व्यतिरेकनिर्देशः भवति। अत्र अत एव इत्यस्य अर्थवर्णने क्लेशः। किं पृष्टम्? आनन्दः आनन्दमयश्च एक एव वा इति पृष्टम्। आनन्दः आनन्दमयश्च एक एव इति समाधानम् उच्यते। आनन्दशब्देन आनन्दमयः उच्यते इत्युक्तम्। अत एव व्यतिरेकनिर्देशश्च इत्युक्तम्। व्यतिरेकनिर्देशस्तु आनन्द आनन्दमयोः भेदसाधकः किल। अत एव आनन्दं ब्रह्मणो विद्वान् इति व्यतिरेकनिर्देशः इति पंक्तिरस्ति। ज्ञायते वा न? आनन्द आनन्दमयोः एकविषयत्वादेव इति श्रुतप्रकाशिका। आनन्द आनन्दमयोः एकविषयत्वे व्यतिरेकनिर्देशः कथं भवति इति चेत् अत्र भावप्रकाशिकायाम् उक्तम् आनन्दो ब्रह्म इत्यादौ ब्रह्मपदसमानाधिकृत आनन्दशब्दस्य आनन्दमयपरत्वाभावे आनन्दं ब्रह्मणो विद्वान् इत्यादौ आनन्दस्य आनन्दं विद्वान् इति पर्यवस्येत्। ततश्च अन्वयस्य इति भावः। भावप्रकाशिका द्रष्टव्या। आनन्दो ब्रह्मेत्यादौ ब्रह्मपदसमानाधिकृत आनन्दशब्दस्य आनंदमयत्वं आनंदमयरूपत्वं स्वीकर्तव्यं। ब्रह्म आनंदो ब्रह्मेत्यादौ ब्रह्मपद समानाधिकरणम् आनंदपदं वर्तते। तस्य आनंदमयः अर्थः इति यदि न स्वीक्रियते तदा आनंदं ब्रह्मणो विद्वान् इत्यत्र आनन्दस्य आनन्दं विद्वान् इति अर्थस्य आनंदो ब्रह्म इत्यत्र आनन्दशब्दः आनन्दमयपरः यदि न तर्हि आनन्दं ब्रह्मणो विद्वान् इत्यत्र ब्रह्मणः इत्यस्य आनन्दस्य इत्यर्थः। कुतः आनन्दो ब्रह्मेति विजानात् इत्यादौ आनन्दशब्दः ब्रह्मपरः इति वक्तव्यम्। अन्यथा आनंदं ब्रह्मणो विद्वान् इत्यत्र ब्रह्मशब्दः वर्तते किल। ब्रह्मशब्दसमानाधिकृतः आनन्दः ब्रह्मणः आनन्दस्य आनन्दं विद्वान् इति स्यात्। यदि आनन्दशब्दः आनन्दमयपरः तर्हि आनन्दमयस्य आनन्दं विद्वान् इति अर्थवर्णनं भविष्यति। आनंदो ब्रह्म इत्यत्र आनन्दशब्दः यदि आनन्दमयपरः तर्हि आनन्दं ब्रह्मणो विद्वान् इत्यत्र आनन्दमयस्य आनन्दं विद्वान् इति अर्थवर्णनं भविष्यति। अतः आनन्दो ब्रह्म इत्यादौ आनन्दशब्दस्य आनन्दमयः एव अर्थः इति व्यतिरेकनिर्देशः इति प्रयोक्तुः अभिप्रायः। अत एव च आनन्दमयमात्मानुपसंक्रामति इति फलनिर्देशश्च अत एव आनन्दमयमात्मानुपसंक्रामति इति। तत्र आनन्दमयः यतः परमात्मा आनन्दमयः यतः परमात्मा आनन्दमयः तत्र आनन्दः आनन्दमयः इति उभयमपि एकमेव। सर्वत्र एकमेव इति न। आनन्दं ब्रह्मणो विद्वान् इत्यत्र आनन्दशब्दः ब्रह्मपरः नास्ति। आनन्दमयस्य यो यः आनन्दः तम् आनन्दं विद्वान् इत्यर्थः। एतमानन्दमयमात्मानुपसंक्रामति इत्यत्र फलनिर्देशः वर्तते। अत एव यदेव आनन्दः आनन्दमयश्च एक एव अत एव इत्यर्थः। आनन्दमयमात्मानुपसंक्रामति इति फलनिर्देशश्च इति मन्त्रमस्ति किल। तत्र
आनन्दशब्दस्य अतएव आनन्दशब्दस्य आनन्दमयशब्दस्य च एकार्थकत्वादेव इत्यर्थः। एकार्थकत्वादेव आनन्दमयमात्मानोपसंक्रामति इति कथं सङ्गच्छते चेत् आनन्दो ब्रह्मेति व्यजानाति इत्यस्ति। ततः परमेव एतमानन्दमयमात्मानोपसंक्रामति इत्यस्ति। आनन्दो ब्रह्मेत्युक्तः यः पदार्थः स एव आनन्दमयशब्देन उच्यते इति ज्ञायते किल। आनन्दमयोः एकत्वादेव आनन्दोपसंक्रामति आनन्दोपसंक्रम्य इति स्थाने आनन्दमय इत्युक्तम्। इदं स्थानप्रमाणम्। क्रमेण किम् उक्तम् तत्र आनन्दमयमात्मानोपसंक्रामति आनन्दमयमात्मानोपसंक्रम्य आनन्दमयमात्मानोपसंक्रामति इति पूर्वमस्ति। तत्रापि यदेष आकाश आनन्दो रस्यादिति आनन्दशब्दः वर्तते। स एव आनन्दः आनन्दमयमात्मानोपसंक्रामति इत्यत्र आनन्दमयशब्देन उक्तः। आनन्दो ब्रह्मेति व्यजानाति इत्यत्र आनन्दशब्दः वर्तते। स एव आनन्दः आनन्दमयमात्मानोपसंक्रम्य इत्यत्र उच्यते। स्थानप्रमाणेन पूर्वं विज्ञानमयमात्मानोपसंक्रामति इत्यस्ति। तत्र विज्ञानमयशब्दस्य विज्ञानशब्दार्थः एव उच्यते। विज्ञानशब्दस्य यः अर्थः स एव विज्ञानमयशब्दस्य अर्थः इत्युच्यते। तद्वत् आनन्दशब्दस्य यः अर्थः स एव आनन्दमयशब्दस्य अर्थः इति ज्ञायते। फलनिर्देशस्य इत्युक्ते इति फलनिर्देशस्य इति आनन्दमयः फलत्वेन निर्दिश्यते। पूर्वं स्वामिनिमित्तम् आनन्द एव फलत्वेन आनन्दमयः एव फलं। फलं ब्रह्मैव फलं सत्यं, परन्तु तदेव ब्रह्मैव फलं वर्तते। परन्तु आनन्दशब्देन कुत्रचित् उक्तं किल। इदानीं किम् आनन्दमयी उपसंक्रामति इति आनन्दमयः एव फलत्वेन इदानीम् उक्तम् इति कृत्वा यतः आनन्दमयशब्द वाच्ययोः ऐक्यं तदेव फलमेकमेव इति आगच्छति। तथा नास्ति भोः, भवतः किमर्थं तत्र कन्फ्यूषन् क्रियते। आनन्दो ब्रह्मेति व्यजानाति इत्यस्ति, आनन्दमयमात्मानोपसंक्रम्य इत्यस्ति, यदेष आकाश आनन्दो रस्यादि इत्यस्ति, आनन्दमयमात्मानोपसंक्रामति इत्यस्ति। स्थानप्रमाणं वर्तते। विज्ञानमयस्थाने विज्ञानमयमात्मा विज्ञानम् इति यदुक्तं तदेव विज्ञानमयमात्मानोपसंक्रामति इत्युच्यते। आनन्दशब्देन यदुक्तं तदेव आनन्दमयमात्मानोपसंक्रामति इत्युच्यते। भगवानेव किल फलम्। तत्र उत्तरे च अनुवाके इदमेव अनुवर्तते। उत्तरे च अनुवाके भृगुवल्यां पूर्वानुवाकोक्तानाम् अन्नमयादीनाम् अन्नं ब्रह्मेति व्यजानात्, प्राणो ब्रह्मेति व्यजानात्, मनो ब्रह्मेति व्यजानात्, विज्ञानं ब्रह्मेति व्यजानात् इत्यादिकं उक्त्वा आनन्दो ब्रह्म इत्यपि आनन्दमयस्यैव प्रतिपादनमिति विज्ञायते। तत्र पश्यतु, अन्नं, प्राणः, मनः, विज्ञानम्, आनन्दः इत्येव उक्तम्। पूर्वस्मिन् अनुवाके किम् उक्तम्? अन्नमयः, प्राणमयः, मनोमयः, विज्ञानमयः इत्युक्तम्। तत्स्थाने अत्र अन्नं, प्राणः, मनः, विज्ञानम्, आनन्दः इत्युक्तम्। अतः पूर्वोक्तः आनन्दमयः एव तस्मिन्नेव स्थाने तस्मिन्नेव पर्याये आनन्दमयशब्देन उच्यते इति ज्ञातुं शक्यते। तथैव अत्रापि तत्रापि आनन्दमयमात्मानोपसंक्रम्य इत्युपसंहृतम्। तदेव आनन्दमयशब्दयोः एकार्थकत्वादेव उपसंहारे आनन्दमयमात्मानोपसंक्रम्य इत्युक्तम्। आनन्दो ब्रह्मेति व्यजानादि इत्युक्त्वा आनन्दोपसंक्रम्य इति किल वक्तव्यम्। आनन्दमयोपसंक्रम्य इत्युक्त्वा तयोः एकार्थकत्वं शब्दयोः। अतः प्रधानशब्दाभिलप्यात् अर्थान्तरभूतस्य ब्रह्मणः जीवशब्द अभिलपनीयादपि
वस्तुनः अर्थान्तरत्वं सिद्धम् इति स्थितिः। अत्र अधिकरणार्थम् उपसंहरति इति श्रुतप्रकाशिका। तत्र श्रुतप्रकाशिकायाः अर्थवर्णनं करोमि। पूर्वपक्षी आनन्दमयः प्रत्यगात्मा इत्युक्तवान्। सिद्धान्ती किम् उक्तवान्? आनन्दमयः परमात्मा इत्युक्तवान्। पूर्वपक्ष हेतवः के? सिद्धान्तहेतवः के? पूर्वपक्षपरिहारहेतवः के? इति त्रयः अंशाः अस्माभिः ज्ञातव्याः। पूर्वपक्षहेतवः के? सिद्धान्तहेतवः के? पूर्वपक्षपरिहारहेतवः के? इति त्रयः अंशाः अस्माभिः अत्र निरूपणीयाः। पूर्वपक्षी उक्तवान् तत्त्वमसि इति जीवसामानाधिकरण्यम् उक्तम्। तत्त्वमसि इति जीवसामानाधिकरण्यम् उक्तम्। अतः तत्र जीव एव आनन्दमयः इति। शारीरत्वश्रवणात् इत्युक्तवान्। शरीरसम्बन्धश्रुतः इति द्वितीयः हेतुः। शोध्यत्वम् उक्तम्। तत्र शोध्यत्वं शुद्धन्ताम् अन्नमय प्राणमय मनोमय विज्ञानमयानन्दमयामे शुद्धन्ताम् इत्युक्तम्। तत्र आनन्दमयस्यापि शोधनं भवति। यदि आनन्दमयः परमात्मा तस्य शोधनं कथं भवति इति तृतीयः हेतुः। जीवस्य तु शोधनं भवितुमर्हति। जीवस्य शोधनं कथं भवति? तत्र प्रसंस्कृतत्वं। जीवस्य संस्कारः भवितुमर्हति। तत्संस्कारः जीवस्य तस्य यः कर्मसम्बन्धः तस्य निराकरणार्थं यज्ञाद्यनुष्ठानं यज्ञाद्यनुष्ठानोपकृत उपासनानुष्ठानम् इति वक्तुं शक्यते। अनन्तरं विकारश्रवणम्। आनन्दमयः इति मयप्रत्ययः मयद्वैतयोः इत्युक्तरीत्या तत्र विकारार्थे भवति। प्राप्यत्व आनन्त्यादीनाम् अवस्थाभेदेन उत्पत्तिः। प्राप्यत्वं कथं भवति जीवस्य? ब्रह्मविदाप्नोति परम् इति कथं सङ्गच्छते? अवस्थाभेदेन। आनन्त्यं कथं सम्भवति? सचानन्त्याय कल्पते इति जीवः कथम् अनन्तः भवति? सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यस्ति। अनन्तत्वं जीवस्य कथं भवति इति चेत् अवस्थाभेदेन धनोभूतज्ञानस्य विकासः सम्पूर्णः यदा भवति तदानीं धनोभूतज्ञानद्वारा यद् विभूतमस्ति जीवस्य तत् हृदि निधाय सत्यं ज्ञानम् अनन्तम् इत्युक्तम्। अनन्तरं ज्ञानस्वरूपत्व वाङ्मनसनिवृत्तविधानरूप अर्थगुणनिषेधश्च। ज्ञानस्वरूपत्वं वाङ्मनसनिवृत्तिश्च। ज्ञानस्वरूपत्व वाङ्मनसनिवृत्ति तयोः अभिधानरूपः यः अर्थगुणनिषेधः। अर्थतः गुणनिषेधः। साक्षात् गुणनिषेधः न कृतः किल? निर्विशेषम् इति अत्र नोक्तं किल? आनन्दमयस्य प्रत्यगात्म अव्यतिरिक्तत्वे हेतुः। एवं षड्हेतवः उक्ताः सिद्धान्ते। स्वतःसिद्ध निरतिशय दशाशिरस्क आनन्दाभ्यासः। स्वतःसिद्धः निरतिशय दशाशिरस्क आनन्दाभ्यासः। अयम् आनन्दः स्वतःसिद्धः निरुपाधिकः इति। मुक्ते असम्भवन् अयम् आनन्दः निरतिशय दशाशिरस्कः। मुक्तेपि निरतिशय दशाशिरस्कः आनन्दः अस्ति। श्रोत्रे सजाम अकामः तस्य इति सर्वमपि मुक्ते अधिदिष्टं वर्तते, परन्तु निरुपाधिकं नास्ति किल? स्वतःसिद्ध निरतिशय दशाशिरस्क आनन्दाभ्यासः। आनन्दयितृत्वं कोह्येवान्यात् इति तद्धेतुव्यपदेशाच्च इत्यत्र उक्तः हेतुः। भयाभयहेतुत्वं। भयाभयहेतुत्वं कस्मिन्नपि सूत्रे नास्ति। भयाभयहेतुत्वं समस्तप्रशासितत्वम् इदमपि सूत्रे नास्ति।
भीषास्मात् वातः भवते मया पूर्वमेव उक्तं मरुत्तरणिपावक त्रिदशनाथ कालादय सुकृत्यमधिकुर्वते त्वदपराधतो बिभ्यतः अभीतिस्तवे मरुत्तरणिपावक त्रिदशनाथ इंद्र कालादय यमः मृत्युर्धावति पंचम इति सुकृत्यम अधिकुर्वते तदपराधतो बिभ्यतः भीषास्मान् वातः भवते समस्त प्रशासन प्राप्यत्वम् अस्मिन्नस्य च तद्योगं शास्त्रि सूत्रोक्तं निरुपाधिक विपश्चित्वम् नेतरोनुपत्तेः बद्धमुक्तयोः असंभावितम् आकाशादि समस्त जगत्कारणत्वम् इदं तु योजितं तत्र सूत्रे नास्ति बद्धदशायामेव विज्ञानमया जीवात् भेदव्यपदेशः भेदव्यपदेशाच्च सूत्रमस्ति किल तत्र विज्ञानमयाद् अन्यत्वं तत्र उक्तमस्ति करणकळेबराद्यनपेक्ष सत्यसङ्कल्पत्वं कामाच्च नानुमानापेक्षा अनुमानशब्दस्य करणकळेबरम् इत्यर्थः शरीरमर्थः कर्णबले कळेबराद्यनपेक्ष सत्यसङ्कल्पत्वम् मुक्तानां निरतिशय भोग्यत्वम् इदम् अस्मिन्नस्य च तद्योगं शास्ति इत्यत्र इदं वर्तते पूर्वं प्राप्यत्वम् इत्युक्तं तदपेक्षया अत्र स्पष्टं वर्तते सोऽस्तुते सर्वान् कामान् सह ब्रह्मणा विपश्चिता इत्यत्र यद् प्राप्यत्वम् उक्तं तद् प्राप्यत्वं पूर्वमुक्तम् अत्र दशहेतवः सिद्धान्तहेतवः इतः परं पूर्वपक्षपरिहारार्थं केचन अंशाः शरीरशरीरी भावः अत एव इदं शास्त्रं शारीरकम् इत्युच्यते इत्युक्तं किल शारीरत्वं तावत् ब्रह्मणः निरुपाधिकं सङ्गच्छते स एव वस्तुतः शारीरः तस्य निरुपाधिकत्वं प्रसाद्यत्वं शोध्यत्वं प्रसाद्यत्वरूपं शोध्यत्वं तत्तदर्थानुगुणमिति तत्प्रसाद्यत्वरूपम् इति अधिकरणसारावल्याम् उक्तम् आनन्दवयस्य कथं शोधनं भवति चेत् शोध्यत्वं तत्र तत्र भिन्नं सर्वेषाम् एकरूपेण शोधनं न भवति वयं लोके पश्यामः किल तत्र धर्मशास्त्ररीत्या ताम्रपात्रस्य कथं शोधनं कर्तव्यं तिन्त्रिणी मृत्तिका उभाभ्यां ताम्रपात्रस्य शोधनं कर्तव्यम् पितृपात्रस्य शोधनकाले गोमयस्य योजनं कर्तव्यम् रजतपात्रस्य शोधनकाले तृतीयमिति वदन्ति किल तस्य सुन्नं तस्य योजनं तेन कर्तव्यम् सुवर्णस्य अभ्यो हिरण्यं पुनन्ति इति जलेनैव क्षालनम् अन्यत्किमपि नास्ति एवमस्ति इति शोध्यत्वं तत्तत्पदार्थानुगुणं भिद्यते धर्मशास्त्ररीत्या तद्वत् भगवतः शोधनं नाम किं भगवतः संस्कारः वा तथा नास्ति तस्य प्रसाद्यत्वं तस्य प्रसादः यथा भवेत् तथा अस्माभिः कार्यं कर्तव्यम् अतः शोध्यत्वकथनं न आरोपणीयम् बद्धदशायामेव भेदव्यपदेशस्य अवस्थाभेदेन निर्वाहानुपत्तिः तत्र भवता उक्तम् अवस्थाभेदेन उपपत्तिः ब्रह्मविदाप्नोति परम् इत्यत्र स्वस्यैव प्राप्यत्वं सम्भवति अवस्थाभेदेन इत्युक्तं तत्र उच्यते अवस्थाभेदेन निर्वाहः कर्तुं न शक्यते बद्धदशायामेव भेदः उक्तः वर्तते तद् अवस्थाभेदेन वक्तुं न शक्यते प्राचुर्यसम्भवः इति कश्चित् विकारश्रवणम् इत्युक्तं किल विकारेपि प्राचुर्यात् इति सूत्रे प्राचुर्येपि प्राचुर्यार्थे मयटः सम्भवात् इत्युक्त्वा ब्रह्मण्यपि प्राचुर्यसम्भवः इत्युक्तम्
विकारशब्दान्नेचेन प्राचुर्यादित्यत्र प्राचुर्यार्थमयसम्भवात् इति तत्र अर्थः प्राचुर्यात् ब्रह्मणि आनंद प्राचुर्यादि व्याख्यानं कृतम्। अतः मया पुनः एकवारम् उक्तमस्ति भाष्ये किमुक्तं प्राचुर्यात् ब्रह्मण्यपि आनंद प्राचुर्यं सम्भवति इत्युक्तम्। परस्मिन् ब्रह्मणि आनंद प्राचुर्यात् इत्युक्त्वा प्राचुर्यार्थे मयट सम्भवात् इत्युक्तम्। बद्धदशायामेव भेदव्यपदेशस्य अवस्थाभेदेन निर्वाह अनुपत्तिः। अनन्तरं ज्ञानत्वं कथं सम्भवति ब्रह्मणः ज्ञानशब्देन कथं व्यवहारः इति चेत् सत्यं ज्ञानमनन्तं ब्रह्म ज्ञानशब्देन कथं व्यवहारः इति चेत् प्रभाप्रभावन्यायेन स्वरूपतो धर्मतश्च ज्ञानत्वं सम्भवति। धर्मद्वारापि ज्ञानं स्वयमपि ज्ञानं वाङ्मनसनिवृत्तेः इयत्ताराहित्यनिबन्धनत्वं तत्र उक्तं ज्ञानस्वरूपत्वं वाङ्मनसनिवृत्तिश्च अत्र उक्तमिति कृत्वा निर्विशेषत्वं लभ्यते इत्युक्तं। ज्ञानस्वरूपत्वं तु ब्रह्मणि सुतरां सम्भवति स्वरूपतो धर्मतश्च ज्ञानस्वरूपत्वं सम्भवति। वाङ्मनसनिवृत्तिर्नाम न निष्प्रमाणकत्वं वाङ्मनस अपरिच्छेद्यत्वं। कालिदासेन उक्तं प्रत्यक्षोऽप्यपरिच्छेद्यः मह्यादिर्महिमा तव आप्तवादनुमानाभ्यां साध्यं त्वां प्रति का कथा। कालिदासस्य श्लोकः वेदान्तरीत्या वर्तते। अद्वैतभिरपि अयं श्लोकः उपाद्यते अस्माभिः स्वीक्रियते। प्रत्यक्षोऽपि मह्यादिः प्रत्यक्षः वर्तते परन्तु अपरिच्छेद्यः भवतां महिमा। एतादृशमहिमशालिनम् आप्तवाच अनुमानाच्च कश्चित् साधयितुम् इच्छति किल। आप्तवाद अनुमानाभ्यां साध्यं त्वां प्रति का कथा कथं कर्तुं शक्यते। प्रत्यक्षोऽपि अपरिच्छेद्यः मह्यादिर्महिमा तत्र अपरिच्छेद्यमहिमा भवतः वर्तते। प्रत्यक्षेणैव अवगतः अयं महिमा अपरिच्छेद्यः वर्तते। आप्तवाच अनुमानेन कथं साधयितुं शक्यते इति तेन उक्तम्। एवं मया अर्थः अत्र स्वीकृतः वर्तते विचारणीयः। परन्तु अयं श्लोकः कालिदासस्य वर्तते। इतः परं शाङ्करभाष्ये वृत्तिकारमतम् इति रीत्या आनन्दमयोऽभ्यासात् इत्यत्र आनन्दमय परमात्मा इति उपन्यस्य इदं वृत्तिकारमतं न युक्तं। ब्रह्मपुच्छं प्रतिष्ठा इति वर्तते। पुच्छमेव ब्रह्म आनन्दमयवाक्ये पुच्छत्वेन उक्तं यद् वर्तते तदेव ब्रह्म इति निरूपितं। तदनुसारेण सूत्राणि शाङ्करभाष्ये व्याख्यातानि। कानिचन सूत्राणि व्याख्याय एवमेव अन्यानि सूत्राणि व्याख्यातव्यानि इत्युक्तं। परिमळे सर्वाणि सूत्राणि व्याख्यातानि इति मया श्रुतं। परन्तु शाङ्करभाष्ये इदं वृत्तिकारमतम् इति अङ्गीकृत्य खण्डनं कृतं। तत् पुच्छब्रह्मवादं खण्डयति। षष्ठ्या अन्यत्वम् अवेदि ब्रह्मपुच्छं प्रतिष्ठा आनन्दमयस्य पुच्छं षष्ठ्या अन्यत्वम् अवेदि ज्ञातं वर्तते। ब्रह्मणः पुच्छत्वम् उक्तं। पुच्छं कस्य आनन्दमयस्य पुच्छं षष्ठ्या अन्यत्वम् अवेदि
नैनम् अवदत् श्लोकः तत्र श्लोकः वर्तते किल उपरितनश्लोकः आनन्दमयं न वदति ब्रह्म एव वदति असन्नेव स भवति असत् ब्रह्मेति वेदते तत्र ब्रह्म एव उक्तमस्ति आनन्दमयः नास्ति न च अज्ञातता एतत् सर्वम् अत्रैव भाष्ये उक्तं न च अज्ञातता तत्र आनन्दमयस्य लोकतः ज्ञातत्वं वर्तते ब्रह्मण एव अज्ञातत्वं वर्तते न च अज्ञातता ज्ञातस्यास्य तथापि न अवयविता अस्तु ज्ञातम् इति स्वीक्रियताम् अवयवित्वं कथं भवति ब्रह्मणः इति अनन्तरं प्रश्नः न अवयविता तस्य अन्य आत्माश्रुतः अन्योन्तरात्मा आनन्दमयः इत्युक्तं तदनन्तरं तस्यैष एव शारीरात्मा यः पूर्वस्य इति एष एव तस्य आनन्दमयस्य अन्यः कश्चित् आत्मा उक्तः वर्तते शोध्यत्वं विकारवाचकवचः मयक् प्रत्ययः तद्ब्रह्म पुच्छं भवेत् न तु आनन्दमयः स च अन्नमयवत् कोशो बहिः कथ्यते बहिः वर्तमानः कोशः एव यथा अन्नमयः तथा आनन्दमयोऽपि पुल्लिङ्गान्तप्रधानप्रकृतवचो रूपणं चाप्यनन्यै तत्र उक्तं पुल्लिङ्गान्तप्रधान पुल्लिङ्गान्तं सोकामयत इति अनन्तरवाक्ये पुल्लिङ्गेन परामर्शः वर्तते पुल्लिङ्गान्त प्रधान प्रकृत परवचः प्रधानं यत् प्रकृतं तद्विषयकं वचः पुल्लिङ्गान्तं वर्तते सोकामयत बहुस्यां प्रजायेति इति ब्रह्मैव प्रधानं स्यात् प्रकृतवाक्ये तर्हि तदा कामयत इति किल स्यात् रूपणं चापि अनन्यैः ब्रह्मपुच्छं प्रतिष्ठा इति तत्र आनन्दमय अनन्येन ब्रह्मणा पुच्छत्वेन रूपणं कृतमस्ति ज्ञायते वा अनन्यैः श्लोकाः पुच्छं न चाहुः स्वरसमपि नः सूत्रम् अन्योन्तरो न स्वरसमपि हि नः सूत्रम् अस्माकं पक्षे सूत्रं स्वरसम् आनन्दमयोऽभ्यासात् किल उक्तम् पुच्छम् अभ्यासादिति नोक्तम् अन्योन्तरो न तद् सर्वस्यापि वचनं कृत्वा अनन्तरम् आनन्दमयात् अन्योन्तर आत्मा इति तु नोक्तं किल अन्योन्तरो न षष्ठ्यादिश्च अंशभावात् षष्ठी विभक्तिर्वर्तते तेन भेदः ज्ञायते इत्युक्तं किल अंशभावात् अंशांशिनोः विषये षष्ठी विभक्तिः भवितुमर्हति निरतिशयतया रूपणात् तत्र आनन्दस्तु प्रसिद्धः किल तद्विषये अज्ञातता नास्ति किमर्थं तद् रूपणं कर्तव्यं लोके यद् अज्ञातमस्ति तर्हि रूपणादिकम् अपेक्षितम् आनन्दस्तु ज्ञातः किल इति चेत् निरतिशय आनन्दस्तु न ज्ञातः सामान्य आनन्दः ज्ञातः निरतिशय आनन्दस्तु न ज्ञातः निरतिशयतया रूपणात् आनुरूप्यात् शोध्यत्वं तत्तद्वस्तु अनुगुणं भवति आनुरूप्येण शोधनं तद् प्रसाद्यत्वरूपं पर्यायत्वात् अनन्तरं पर्यायत्वं तत्र ब्रह्मशब्दः आत्मशब्दः आनन्दमयशब्दश्च पर्यायतया पठितः यत् प्रथमतः ब्रह्मशब्दः अनन्तरं तत्स्थाने आत्मशब्दः अनन्तरं तत्स्थाने आनन्दमयशब्दः पुनः तत्स्थाने ब्रह्मशब्दः तत्स्थाने आत्मशब्दः एते सर्वेपि तत्स्थाने पठितः अनन्यात्मकवचनतया मुख्यहेतुः परास्तः अनन्यात्मकवचनतया तस्यैष एव शारीरात्मा इत्यस्ति किल अन्येषां विषये भेदः
अत्र तु स्वयमेव आधारः अनन्याधारत्वम् उक्तम् अनन्यात्मकवचनतया उच्चहेतुः परास्तः ज्ञातं वा इतः परम् अन्तरधिकरणं वर्तते यद्यपि मन्दपुण्यानां जीवानां कामात्यगसृष्टिः तत्र मन्दपुण्याः जीवाः तेषां कामात् जगत्सृष्टिः न भवति परन्तु कामात् जगत्सृष्टिर्वा अतिशयित आनन्दयोगः भयाभयहेतुत्वं प्राप्यत्वम् एतत् सर्वम् एतेषां न भवति परन्तु विलक्षणपुण्यानाम् आदित्य इंद्र प्रजापति प्रभृतीनाम् इदं सम्भवति पूर्वाधिकरणेन सङ्गतिः पूर्वाधिकरणे आनन्दवल्ली विषयः आनन्दवल्यां सयश्चायं पुरुषे यश्चासावादित्ये इत्युक्तम् सः आनन्दमयः परमात्मा कुत्र वर्तते यश्च असौ आदित्ये आदित्यमण्डलान्तरवर्ती इत्युक्तम् तर्हि आदित्यमण्डलान्तरवर्ती तु प्रसिद्धः जीवः किल तर्हि आनन्दमयः प्रसिद्धजीवः कुतः न भवेत् ज्ञातं वा आनन्दमयः तत्र जगत्कारणम् इति पूर्वाधिकरणे उक्तम् सः आनन्दमयः जीव एव कीदृशजीवः तत्रैव उक्तं किल सयश्चायं पुरुष यश्चासावादित्ये इत्युक्तं किल आदित्यमण्डलान्तर्वर्ती जीव एव सः उपचितपुण्यविशेषः इति पूर्वं निराकृतं कामाचरण अनुमानापेक्षा इत्यत्र चतुर्मुखादीनां कारणत्वं तु अनुमानापेक्षा वर्तते इति तत्रैव उक्तं तस्य कथम् इदानीं लक्षणपुण्यसिद्ध प्रजापतिप्रभृतीनां कामादेव शक्तिः संगच्छति तत्र यदि तादृशम् उपनिषद्वाक्यं भवति तत्सर्वमपि गच्छति इदानीं तस्मिन् अधिकरणे युक्तिः किल उक्ता कामाचरण अनुमानापेक्षा इति इदानीं तत्र सङ्गतिकथनकाले अस्माभिः युक्तिम् आश्रित्य सङ्गतिः नोच्यते किल आनन्दवल्यामेव उपनिषदा किम् उक्तम् सयश्चायं पुरुषे यश्चासावादित्ये इति स्वयम् उपनिषदेव वदति तर्हि उपनिषदि कथयन्त्यां सत्यां तर्हि तदुपरि प्रश्नः न कर्तव्यः इति पूर्वपक्षः आशयः तदनुसारेण सर्वे वदनीयम् चेत् तत्र वदति अन्तस्तद्धर्मोपदेशात् इति तत्र छान्दोग्ये विषयवाक्यं वर्तते येषः अन्तरादित्ये हिरण्मयः पुरुषो दृश्यते हिरण्मयश्मश्रुः हिरण्यकेशः आप्रणथात् सर्व एव सुवर्णः येषः अन्तरादित्ये अत्र आदित्य शब्दः आदित्ये अन्तः यः येषः हिरण्मयः पुरुषः दृश्यते इत्यर्थे आदित्ये अन्तः नाम आदित्य शब्दः मण्डलवाची आदित्य जीववाची नास्ति दित्यादित्य प्रत्युत्तरपदान्यः इति सूत्रम् दित्यादित्य प्रत्युत्तरपदात् न्यः इति न्यः प्रत्ययः भवति अतः आदित्यः इति रूपं मण्डलार्थ्य ज्ञायते वा तत्र दिति अदिति अस्ति किल दिति अदिति पति दित्यादित्य प्रत्युत्तरपदात् न्यः इत्यस्ति अत्र किं भवति आदित्यमण्डले कश्चित् पुरुषः वर्तते सः हिरण्यश्मश्रुः हिरण्यकेशः आप्रणथः सर्वैव सुवर्णः सुलभतया अस्य अर्थः वक्तुं शक्यते वाक्यकारः उक्तवान्
हिरण्मय इति रूपसामान्य चन्द्रमुखवत् इति चन्द्रमुखम् इत्युच्यते। मुखं चन्द्रः इत्युक्तौ कोऽर्थः चन्द्रसदृशः इति। हिरण्मयपुरुषः इत्यत्र हिरण्मय इति रूपसामान्य रूपसादृश्यात् इति वाक्यकारेण उक्तमस्ति। कः विवक्षितांशः अत्यन्तं शोभनः इत्यर्थः। तावदेव तत्र हिरण्यकेशः हिरण्यश्मश्रुः आपणकः सर्वे एव सुवर्णः इत्युक्तौ तद् रम्यं न भवति, अत्यन्तं रमणीयः भवति इत्येव अर्थः। चन्द्रः मुखं मुखं चन्द्रः चन्द्र एव मुखम् इत्यादिकम् उच्यते। चन्द्र एव मुखं कस्याश्चित् स्त्रियः भवति कोऽपि पश्यति वा? एवं वर्तुलाकारं मुखम् अत्यन्तं प्रकाशमानं भवति चेत् कोऽपि पश्यति वा? कोऽपि न पश्यति। तत्र यावान् अंशः ग्राह्यः तावान् अंशः गृहीतव्यः। हिरण्यश्मश्रुः हिरण्यकेशः इत्युक्तौ तस्य यथा कप्यासं पुण्डरीकम् एवम् अक्षिणी दृश्यते इत्यस्ति किल। केन दृश्यते? योगिभिः दृश्यते। आदित्यमण्डले वर्तमानपुरुषः भवता मया च न दृश्यते, योगिभिः दृश्यते। त्वग्रिया वाचा अग्रिया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः इति उक्तमस्ति। तस्य यथा कप्यासं पुण्डरीकम् एवम् अक्षिणी, यथा पुण्डरीकं कप्यासं पुण्डरीकं भवति एवम् अक्षिणी भवतः इति। कप्यासम् इत्यस्य षड् अर्थाः उक्ताः। त्रयः अर्थाः पूर्वपक्षे, त्रयः अर्थाः सिद्धान्ते। अत्र कः अर्थः वक्तव्यः इति चेत् सुलभतया भगवता वेदार्थसङ्ग्रहे कथितं। किं कथितम् इति चेत् गम्भीरांश समुद्भूत सुमृष्टनाळ रविकर विकसित पुण्डरीकदल अमलायत ईक्षणः। गम्भीरांभ समुद्भूत, गम्भीर अम्भः अगाध अम्भः वर्तते, तस्मात् समुद्भूतं सुमृष्टनाळं स्नाळम् अथ च रविकर विकसित पुण्डरीकदलं तादृश पुण्डरीकदलवत् अमल आयत ईक्षणः, शुद्ध आयत दीर्घ ईक्षणं यस्य वर्तते सः इत्यर्थः। अत्र अहम् एकमर्थं वदामि। महान् विचारः अत्र। कपिः नाम सूर्यः, कपिर्बभस्ति तेजनम् इति वैदिकप्रयोगः। कपिः कं पिबति इति कपिः, कपिर्बभस्ति तेजनम् इति सूर्यविषये श्रुतिः वदति। तस्य आसं मण्डलं कप्यासं सूर्यमण्डलम् इत्यर्थः। यथा सूर्यमण्डलं हृदयपुण्डरीकञ्च परमात्मनः उपासनस्थानं, तथा तस्य उपासकस्य अक्षिणी अपि उपासनस्थानम् इति एकः अर्थः। अयं नोपपद्यते इति लिखितमस्ति। तत्र एवम् अर्थाः उक्ताः खण्डिताः। कपिः कं पिबति इति कपिः, सूर्यः तेन आस्यते क्षिप्यते विकस्यते इति कप्यासम्। वाक्यकारः उक्तवान् आदित्यक्षिप्तं वा श्रीमत्वादिति। आदित्यक्षिप्तम् आदित्येन विकसितं कप्यासम्
वा इति पूर्वपक्षं व्यावृत्त्यर्थः आदित्यक्षिप्तं वा श्रीमत्वात् श्रीमत्वात् नाम शोभावत्वात् श्रीहीनं शोभा कप्यासं पुण्डरीकं तत्र आदित्येन विकसितं तत्र पुण्डरीकं वर्तते किल तत् पुण्डरीकं यथा वर्तते तद्वत् भगवतः अक्षिणी भवतः इति अत्र बहवः विचाराः सन्ति मीमांसाविचारोऽपि वर्तते अत्र तत्सर्वं समयान्तरे पश्यामः तस्य उदिति नाम अस्मिन् विषये विचारः यदि आवश्यकः तर्हि तत्त्वसारव्याख्याने द्रष्टुं शक्यते तत्त्वसारव्याख्याने च यावान् अर्थः वर्तते तावान् अर्थः सुधप्रकाशिकायां वर्तते सुधप्रकाशिकायां विस्तरेण सरलरीत्या वर्णनं कृतमस्ति तत् षड् अर्थाः अत्र वर्णिताः प्रामाणिकः एकः अर्थः मया वर्णितः तत्र कप्यासं कपिना आस्यं तत्र विकसितं क्षिप्तम् आदित्यक्षिप्तं वा श्रीमत्वा इति वाक्यकारवचनानुसारेण तत्र सूर्येण विकसितं शोभायमानं पुण्डरीकं तद्वद् भगवतः अक्षिणी भवतः इति तदुपरि वर्तते तस्य उदिति नाम इति तस्य उदिति नाम इत्यस्य अर्थः तस्य भगवतः उदिति इति नाम उत इति नाम तस्य भगवतः उति इति नाम कुतः स एष सर्वेभ्यः पापेभ्यः उदितः सः सर्वेभ्यः पापेभ्यः ऊर्ध्वं वर्तते पापात् पृष्ठः वर्तते अतः तस्य उत इति नाम उदेति ह वै सर्वेभ्यः पापेभ्यः एवं वेद यः जनः भगवान् उत इति जानाति सः सर्वेभ्यः पापेभ्यः उदेति इति तस्य ऋक् साम च गेष्टौ ऋक् साम एतद् गानरूपे गेष्टौ नाम गानविशेषौ तस्य भगवतः ऋक् साम च गानविशेषौ भवतः तस्माद् उद्गीतः यतः भगवतः ऊतु इति नाम यतः भगवतः ऋक् साम च ज्येष्णौ भवतः अतः तत्र ऋक् सामात्मक भक्तिः वर्तते किल भक्तिः उद्गीतः जातः उद्गीतः इति पञ्चभक्तिषु द्वितीया भक्तिः पंचभक्तिषु द्वितीया भक्तिः उद्गीतः निधनमिति अन्ते उद्गीतः इति द्वितीयभक्तिः द्वितीयभक्तिः उद्गीतः वर्तते किल ऋक् साम च द्वितीयभक्तिः भवति तस्मात् ते उद्गाता एतस्य हि गाता यतेव भगवतः उतु इति नाम अतएव उद्गाता भगवन्तं गायति तस्मात् ते उद्गाता एतस्य हि गाता उद्गाता किमर्थं भगवन्तं गायति उदु इति तस्य नाम अस्ति अतः भगवन्तं सः गायति इति रीत्या तत्र उक्तं वर्तते अथ अध्यात्मम् इति आरभ्य इति अधिदैवतम् इत्युक्त्वा अथ अध्यात्मम् उपदिश्यते इति अधिदैवतं देवताविषये उपदिष्टम् अथ अध्यात्मम् इत्यनेन देवता आत्मविषये उपदिश्यते इत्युक्तम् अथ एषः अन्तरिक्षिणी पुरुषोदिश्यते सैवर्ग तत् साम तदुत्थ्यं तद्यजुः तद्ब्रह्म
अथ यः एषः अन्तरक्षिणी पुरुषो दृश्यते सैव ऋक् तत् साम तत् उच्यं तत् यजुः तत् ब्रह्म तस्य एतस्य तदेव रूपं यदमुष्य रूपम् तस्य एतस्य तदेव रूपं यदमुष्य रूपं तस्य यत् रूपं तदेव अस्य रूपं यौ अमुष्य गेष्णौ अमुष्य भगवतः यौ गेष्णौ तावेव अस्यापि गेष्णौ गानविशेषौ यन्नाम तन्नाम इति तस्य यत् नाम तदेव अस्यापि नाम इत्युक्तम् तत्र अमुष्य नाम आदित्यस्थस्य यत् रूपं तदेव रूपम् अन्तरक्षिणी वर्तमानस्य पुरुषस्यापि रूपम् आदित्यमण्डलान्तर्गतस्य यौ गेष्णौ गानविशेषौ तावेव अक्षियन्तर्गतस्यापि तावेव गानविशेषौ भवतः इति यन्नाम तन्नाम तस्य उदीति नाम अस्यापि उदीति नाम तत्र सन्दिह्यते किमयम् आदित्यमण्डलान्तर्वर्ती पुरुषः पुण्योपजय निमित्त ऐश्वर्यः आदित्यादिशब्दाभिरप्यः जीव एव आहोस्थित तदतिरिक्त परमात्मेति अस्मिन् अधिकरणे विशेष क्लेशः कोऽपि नास्ति अस्मिन् अधिकरणे मुख्यः अंशः कप्यासशब्दार्थविचारः श्रुत्यर्थः अपि किञ्चित् अवलोकनीयः भवति तत्र पूर्वपक्षी मन्यते उपचितपुण्यः जीव एव इति कुतः अशरीरत्वश्रवणात् हिरण्यश्मश्रुः हिरण्यकेशः आपणः सर्वे एव सुवर्णः इति सशरीरत्वमत्र श्रूयते अतः सशरीरः जीव किल भवति जीवविशेष आदित्यमण्डलान्तर्वर्ती एव स्वीकर्तव्यः इति पूर्वपक्षः शरीरसम्बन्धो हि जीवानामेव सम्भवति इति शरीरसम्बन्धः जीवस्य भवति तत्र शरीरसम्बन्धः किमर्थः कर्मानुगुणप्रियाप्रिययोगाय हि शरीरसम्बन्धः कर्मानुगुणप्रियाप्रिययोगाय हि शरीरसम्बन्धः शरीरसम्बन्धः किमर्थः कर्मानुगुणं सुखदुःखे अनुभवितुं शरीरसम्बन्धः अपेक्षितः कर्मानुगुणं सुखदुःखे अनुभवितुं शरीरसम्बन्धः अपेक्षितः अतएव हि कर्मसम्बन्धरहितस्य मोक्षस्य प्राप्यत्वम् अशरीरत्वेन उच्यते अतएव कर्मसम्बन्धः यस्य नास्ति तस्य कर्मसम्बन्धरहितस्य मोक्षस्य कर्मसम्बन्धाभाव एव मोक्षः अथवा कर्मसम्बन्धाभाव विशिष्टा या दशा सैव दशा मोक्षः कर्मसम्बन्धाभावरहितस्य मोक्षस्य प्राप्यत्वकथनकाले अशरीरत्वम् उच्यते न स वै सशरीरस्य सतः प्रियाप्रियो अपहतिरस्ति अशरीरं भावसन्तं न प्रियाप्रिये स्पृशतः इति तर्हि मोक्षो नाम अशरीरत्वम् अत्र तु सशरीरत्वं श्रुतं सशरीरत्वं यतः श्रुतं संसारी एव परन्तु अस्मादृशः संसारी नास्ति परन्तु अस्मादृशः संसारी नास्ति विलक्षणः सम्भवति च पुण्यातिशयात् ज्ञानाधिक्यं शक्त्याधिक्यं च तत्र प्रश्नः भोः कथं तत्र अस्य ज्ञानाधिक्यं शक्त्याधिक्यं च भवेत् तादृशशक्तिः तादृशज्ञानं च संसारिणा कथं भवति चेत् पुण्यातिशये सति भवति जगत्सृष्टित्वानुगुणं ज्ञानं तादृशशक्तिश्च अपेक्षिता किल अतएव लोककामेशत्वादि तस्यैव उपपद्यते इति ये च अमुष्मात् पराञ्चो लोकाः तेषां लोकानां
चेष्टे देवकामानाञ्च एवमेव ये अर्वाञ्चो लोकाः मनुष्यकामाः तेषाञ्च ईष्टे इत्यस्ति। नाम देवानां तत्र देवलोकाः मनुष्यलोकाः तेषां कामानाञ्च ईष्टे तेषां कामानां कर्तुं वयं शक्नुमति तेषां यदि इष्टम् अस्ति तत्सर्वं वयं नियमयति इत्यर्थः। तत्सर्वं कथं भवति इति चेत् पुण्यविशेषेण भवितुमर्हति। अतएव लोककामेशत्वादि नियन्तृत्वं कामेशत्वम् ईष्टे इत्यस्य ईशतृत्वम् अर्थः। तदेव अत्र ईशत्वशब्देन उक्तः। स एव ईशत्वशब्देन उक्तः। अतएव लोककामेशत्वादि तस्यैव उपपद्यते। तथैव च उपास्यत्वं फलदायित्वं च यथैव उचितपुण्यविशेषत्वात् जगत्कारणत्वादिकमस्य भवति। अतएव उपास्यत्वं जगत्कारणमेव उपास्यं जगत्कारणमेव फलदायी किल। पापक्षपणकरत्वेन मोक्षोपयोगित्वं च तदेव वदति। पापक्षपणकरत्वेन उदेति हवि सर्वेभ्यः पापभ्यो एवं वेद इत्यस्ति किल। तं यः जानाति तस्य मोक्षो भवति इत्युक्तं। पापं सर्वं पापक्षपणकरः अतः मोक्षोपयोगी वर्तते। अत्र कश्चित् प्रश्नः पूर्वपक्षी देवताविशेषं वदति। देवताविशेषस्य कथं मोक्षोपयोगित्वं। देवताविशेषस्तावत् मोक्षं न ददाति किल। परमात्मा हि मोक्षं ददाति चेत् पापक्षयकरत्वात् मोक्षोपयोगित्वात् मोक्षदाता इति उच्यते। वस्तुतः मोक्षदातृत्वं परमात्मनः वस्तुतः मोक्षदातृत्वं तत्र नारायणस्यैव। एतेषां मोक्षदातृत्वं कथम् इति चेत् पापक्षयं प्रति हेतुत्वम् अस्ति किल। देवताः आराधिताः पापक्षयं कुर्वन्ति। पूर्वपक्षी साङ्ख्य अत्र पूर्वपक्षी साङ्ख्यो वा पूर्वपक्षी साङ्ख्य इति नास्ति। जीवविशेषः एव भवितुमर्हति इति या पृच्छति सा। मनुष्येषु अपि उपचितपुण्यात् केचित् ज्ञानशक्त्यादिभिः अधिकतरा दृश्यन्ते। तदेव वदति मनुष्येष्वपि उपचितपुण्याः केचित् ज्ञानशक्त्यादिभिः अधिकतराः दृश्यन्ते। ततश्च सिद्धगन्धर्वादयः वर्तन्ते। ततश्च देवाः ततश्च इन्द्रादयः। अतः ब्रह्मादिषु अन्यतमः एव एकैकस्मिन् कल्पे पुण्यविशेषेण एवं भूतम् ऐश्वर्यं प्राप्तः। ज्ञायते वा। ब्रह्मादिषु चतुर्मुखादिषु अन्यतमः एव एकैकस्मिन् कल्पे पुण्यविशेषेण एवं भूतम् ऐश्वर्यं प्राप्तः जगत्सृष्ट्यादपि करोति। तत् जगत्कारणत्वं जगदन्तरात्मत्वादिवाक्यम् अस्मिन्नेव पुण्यविशेषे सर्वज्ञे सर्वशक्तो वर्तते। यत्सर्वत्र उपादनीयम्। अतः न जीवादतिरिक्तः परमात्मा नाम कश्चित् अस्ति। एवं सति अस्थूलमरणम् अक्रोष्टम् इत्यादयः वर्तन्ते किल। अस्थूलत्वादयः कथं भवन्ति संसारिषु। संसारिणः स्थूलाः भवन्ति किल चेत् जीवात्मनः स्वरूपे अस्थूलत्वादयः सन्ति किल। मोक्षशास्त्राण्यपि पूर्वोक्तरीत्या जीवस्वरूपप्राप्त्यर्थं यः उपायः तदुपाय उपदेश परं भवति। मोक्षशास्त्रमपि तत्स्वरूप तत्प्राप्त्युपाय उपदेश परं भवति। शुद्ध स्वरूपम् उपदिशन्ति मोक्षशास्त्राणि। तत्प्राप्तिम् उपदिशन्ति मोक्षशास्त्राणि। तत्प्राप्ति उपायमपि उपदिशन्ति इति स्थितिः। एवं प्राप्ते अभिधीयते अन्तस्तद्धर्मोपदेशात्। अन्तः तद्धर्मोपदेशात्
अंतरादित्ये अंतरक्षिणिते यः पुरुषः प्रतीयमानः सः जीवादन्यः सद्धर्मोपदेशात् जीव परमात्मा धर्मस्य उपदेशात् परमात्मा असाध तद्धर्मोपदेशात् जीवासंभावित धर्मो जीव असंभावित धर्मोपदेशात् परमात्मनः एव धर्मः जीवेषु असंभवन् अपहतपाप्मत्वादिः स एष सर्वेभ्यः पाप्मभ्यः उदितः इत्यादिना उच्यते। अपहतपाप्मत्वं जीवस्य धर्मः नास्ति। तत्र वदति अपहतपाप्मत्वं जीवस्वरूपे अस्ति किल चेत् कर्मवश्यता गन्धरहितत्वं कर्मवश्यता गन्धरहित निरुपाधिक अपहतपाप्मत्वं सार्वधिक अपहतपाप्मत्वं जीवस्य नास्ति। अपहतपाप्मत्वं हि अपहतकर्मत्वम् अपहतकर्मत्वं कर्मवश्यत्वाभावः कर्मवश्यता गन्धरहितत्वं कर्मवश्यत्वं तावत् जीवस्य बद्धस्य मुक्तस्य वा अवश्यं वर्तते इति कृत्वा कर्मवश्यता गन्धरहितत्वं जीवस्य नास्ति। कर्माधीन सुखदुःखभागित्वेन कर्मवश्या हि जीवा अतः अपहतपाप्मत्वं जीवादन्यस्य परमात्मन एव धर्मः। अपहतपाप्मत्वम् इत्यस्य कर्मवश्यता गन्धरहितत्वम् इति अत्र व्याख्यानं क्रियते। तत्पूर्वकं स्वरूपोपाधिकं लोककामेशत्वं सत्यसङ्कल्पत्वादिकं सर्वभूतान्तरात्मत्वं च तस्यैव धर्मः। अपहतपाप्मत्वं परमात्मन एव धर्मः। अपहतपाप्मत्वपूर्वकं स्वरूप उपाधिकं स्वाभाविकम् इत्यर्थः। स्वरूप उपाधिकम् इत्यस्य स्वाभाविकम् इत्यर्थः। नित्यपदार्थाः नित्येच्छा सिद्धा इत्यस्य अर्थः नित्यमेव भवन्ति इत्यर्थः। तद्वत् स्वरूपोपाधिकं लोककाम ईशत्वं लोककामेशत्वं नाम लोकानां कामानां च इष्टे लोकशब्दस्य लोकस्तु भुवने जने अधिगणमपि अर्थः तत्र जनाः अपि अर्थः। कामानां तेषां भोग्यपदार्थाः तेषां सर्वेषामपि अयमेव नियन्ता इत्यर्थः। लोककामेशत्वं सत्यसङ्कल्पत्वं सर्वभूतान्तरात्मत्वं एतत् सर्वम् अत्र उक्तमस्ति। तत्सर्वं तस्यैव धर्मः भगवतः एव धर्मः। अस्मिन् प्रकरणे उक्ताः एते धर्माः भगवतः असाधारणधर्मः इति एष आत्मा भवतपाप्मा वज्रो मृत्युविशोकः विजिगत्सः अपिपास सत्यकाम सत्यसङ्कल्पः इत्यत्र छान्दोग्ये एव अष्टमे प्रपाठके प्रतिपादयिष्यते। तथा एष सर्वभूतान्तरात्मा अपहतपाप्मा दिव्योदेव एको नारायणः इति सुबालोपनिषदि उक्तम्। एवञ्च अपहतपाप्मत्वं तत्पूर्वकाः एते लोककामेशत्वादयः धर्माः भगवतः एव असाधारणधर्मः जीवे न सम्भवन्ति। सोकामयेत बहुस्यां प्रजायेय इति उक्त्वा सत्यसङ्कल्पत्वपूर्वक समस्तचिदचिद्वस्तु सृष्टियोगः सोकामयेत बहुस्यां प्रजायेय इति सङ्कल्पः। अनन्तरं सतपोतप्यता सतपस्तप्त्वा इदगं सर्वम् असृजत सृष्टिः सत्यसङ्कल्पत्वपूर्वक समस्तचेचिद्वस्तु सृष्टियोगः निरुपाधिकभयाभयहेतुत्वम्। इदं सर्वं किमर्थम् उच्यते इति चेत् आनन्दमयाधिकरणेन सङ्गतिः अस्ति। भवता तु किम् उक्तम् आनन्दमयाधिकरणेन सङ्गतिः अस्ति इत्युक्तम्। अत्र तु विषयवाक्यं यद्यपि छान्दोग्यवाक्यम् आनन्दमयाधिकरण उक्त अर्थस्य आक्षेपः किल अयम्। अतः आनन्दमयाधिकरणे याः श्रुतयः स्वीकृताः ताः श्रुतयः परमात्मन्येव सम्भवन्ति इत्युच्यते। निरुपाधिकभयाभयहेतुत्वं वाङ्मनसपरिमितिकृत परिच्छेदरहित अनवधिकाशय आनन्दयोगः। भगवतः आनन्दः कीदृशः अनवधिकातिशयः कुतः परिच्छेदरहितः। अयं परिच्छेदः वाङ्मनसाभ्यां क्रियते। वाङ्मनसाभ्यां या परिमितिः तादृशपरिमितिकृतः
परिमाणकृतः यः परिच्छेदः तत्परिच्छेदरहितः यः अनवधिकातिशय आनन्दः आनन्दं ब्रह्मणो विद्वान् इत्युक्तः आनन्दः एतत् सर्वं जीवस्य रसं भवति। अकर्मसम्पाद्याः स्वाभाविकाः धर्माः जीवस्य रसं भवन्ति। ज्ञातं वा? तत्र पूर्वपक्षी उक्तवान् शरीरसम्बन्धः जीवातिरिक्तः न भवति इति। सशरीरत्वं कर्मवश्यतां न प्रतिपादयति, किन्तु सशरीरत्वमात्रेण तत्र जीवत्वं वक्तुं न शक्यते। प्राकृतशरीरवत्वम् अथवा कर्मसम्बन्धप्रयुक्तशरीरवत्वम् यदि भवति तदानीमेव कर्मवश्यत्वं वक्तुं शक्यते। प्राकृतशरीरवत्वमेव कर्मवश्यतां साधयति। भगवतः सङ्कल्पमात्रेण शरीरसम्बन्धः भवति। अजायमानः बहुधा विजायते इत्युच्यते। बहुधा विजायते कथम्? सङ्कल्पमात्रेण बहूनि शरीराणि स्वीकरोति इत्यर्थः। अन्यथा अजायमानः इत्यनेन विरोधः। अजायमानः इत्यस्य प्राकृतजन्मरहितः अपि तत्र चेतनानाम् अनुग्रहाय बहूनि शरीराणि रूपाणि स्वीकरोति इत्यर्थः। सत्यसङ्कल्पस्य इच्छयापि शरीरसम्बन्धसम्भवात्